षट्पञ्चाशत् सर्गः सर्गं 56 लङ्कातः समुत्पतनम्। ततस्तु शिंशुपामूले जानकीं पर्यवस्थिताम् अभिवाद्याब्रवीद्दिष्ट्या पश्यामि त्वामिहाक्षताम्। ततस्थं प्रस्थितं सीता वीक्षमाणा पुनः पुनः भर्तृस्नेहान्वितं वाक्यं हनुमन्तमभाषत। काममस्य त्वमेवैकः कार्यस्य परिसाधने पर्याप्तः परवीरघ्न यशस्यस्ते बलोदयः। शरैः सुसङ्कुलां कृत्वा लङ्कां परबलार्दनः मां नयेद्यदि काकुत्स्थः तत्तस्य सदृशं भवेत्। तद्यथा तस्य विक्रान्तम् अनुरूपं महात्मनः भवत्याः वशूरस्य तथा त्वमुपपादय। तदर्थोपहितं वाक्यं प्रसृतं हेतुसंहितं निशम्य हनुमांस्तस्या वाक्यमुत्तरमब्रवीत्। क्षिप्रमेष्यति काकुत्स्थो हरिवृक्षप्रवरैर्वृतः यस्ते युधि विजित्यारीन् शोकं व्यपनयिष्यति। एवमाश्वास्य वैदेहीं हनुमान् मारुतात्मजः गमनाय मतिं कृत्वा वैदेहीमभ्यवादयत्। ततः स कपिशार्दूलः स्वामी सन्दर्शनोत्सुकः आरुरोह गिरिश्रेष्ठम् अरिष्टमरिमर्दनः तुङ्गपद्मकजुष्टाभिः नीलाभिर्वनराजिभिः सोत्तरीयमिवाम्भोदैः शृङ्गान्तरविलम्बिभिः भोद्यमानमिव प्रीत्या दिवाकरकरैः शुभैः उन्मिषन्तमिवोद्धूतैः लोचनैरिव धातुभिः तोयौघनिस्वनैर्मन्द्रैः प्राधीतमिव सर्वतः प्राधीतमिव विस्पष्टैः नानाप्रस्रवणस्वनैः देवदारुभिरत्युच्चैः ऊर्ध्वबाहुमिव स्थितं प्रपातजलनिर्घोषैः प्राकृष्टमिव सर्वतः वेपमानमिव श्यामैः कम्पमानैः शरद्धनैः वेणुभिर्मारुतोद्धूतैः कूजन्तमिव कीचकैः निःश्वसन्तमिवामर्षात् घोरैराशिविषोत्तमैः नीहारकृतगम्भीरैः ध्यायन्तमिव गह्वरैः मेघपादनिभैः पादैः प्रक्रान्तमिव सर्वतः जृम्भमाणमिवाकाशे शिखरैरभ्रमालिभिः कूटैश्च बहुधा कीर्णैः शोभितं बहुकन्दरैः सालतालाश्वकर्णैश्च वंशैश्च बहुभिर्वृतं लतावितानैर्विततैः पुष्पवद्भिरलङ्कृतं नानामृगगणाकीर्णं धातुनिष्यन्दभूषितं बहुप्रस्रवणोपेतं शिलासञ्चयसङ्कटं महर्षियक्षगन्धर्व किन्नरोरगसेवितं लतापादपसङ्घातं सिंहाद्युषितकन्दरं व्याघ्रसङ्घसमाकीर्णं स्वादुमूलफलद्रुमं तमारुरोह हनुमान् पर्वतं पवनात्मजः रामदर्शनशीघ्रेण प्रहर्षेणाभिचोदितः तेन पादतलाक्रान्ता रम्येषु गिरिसानुषु सघोषाः समशीर्यन्त शिलाश्चूर्णीकृतास्ततः स तमारुह्य शैलेन्द्रं व्यवर्धत महाकपिः दक्षिणादुत्तरं पारं प्रार्थयन् लवणाम्बसः अधिरुह्य ततो वीरः पर्वतं पवनात्मजः ददर्श सागरं भीमं मीनोरगनिवेशितं समारुत इवाकाशं मारुतस्यात्मसम्भवः प्रपेदे हरिशार्दूलो दक्षिणादुत्तरां दिशं स तदा पीडितस्तेन कपिना पर्वतोत्तमः रराससहतैर्भूतैः प्रविशन् वसुधातलं कम्पमानैश्च शिखरैः पतद्भिरपि च द्रुमैः तस्योरुवेगोन्मथिताः पादपाः पुष्पशालिनः निपेतुर्भूतले रुग्णाः शक्रायुधहता इव कन्दरान्तरसंस्थानं पीडितानां महौजसां सिंहानां निनदो भीमो नभो भिन्दन् शुश्रुवे स्रस्तव्याविद्धवसना व्याकुलीकृतभूषणाः विद्याधर्य समुत्पेतुः सहसा धरणीधरात्
अतिप्रमाणा बलिनो दीप्तजिह्वा महाविशाः निपीडितशिरोग्रीवा व्यवेष्टन्तमहाहयः किन्नरोरगगन्धर्व यक्षविद्याधरास्तदा पीडितं तं नगवरं त्यक्त्वा गगनमास्थिताः स च भूमिधरः श्रीमान् बलिना तेन पीडितः सवृक्षशिखरोदग्रः प्रविवेश रसातलं दशयोजनविस्तारः 30 योजनमुच्छ्रितः धरण्यां समतां यातः स बभूव धराधरः सलिलङ्गयिषुर्भीमं सलीलं लवणार्णवं कल्लोलास्फालवेलान्तम् उत्पपातनभो हरिः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 56 सर्गः।